सरस्वती धियं दृष्ट्या वीणापुस्तकधारिणी हंसवाहनसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तमष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्रीं च दशमं वरदायिनी एकादशं क्षुद्रघण्टद्वादशं भुवनेश्वरी ब्रह्मि द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्य प्रसन्नपरमेश्वरी सा मे वसतु जिह्वाग्रे ब्रह्मरूपसरस्वती।